नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं शिशुपालवध महाकाव्यस्य प्रश्नोत्तरस्य द्वादश भागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। उच्चैस्रवाः कस्य अश्वाः भवति? इन्द्रस्याश्वस्य नाम किम्? उच्चैस्रवाः। बलं किम्? सैन्यम्। ऐरावताः कस्य गजाः भवति? इन्द्रस्य। इन्द्रप्रशंसाम् अकृत्वा रावणः कस्य प्रशंसामकरोत्? उच्चैस्रवसः। अशक्नुवन् अत्र समासः कः? नहि तत्पुरुष समासः। अधीरलोचनाः कः? इन्द्राः। अन्यपक्षे उलूकश्च। सहस्ररश्मीः कः? सूर्याः। हेमाद्रीः कः? रत्नपर्वताः अथवा मेरु सुमेरु पर्वतौ च। मूषिकाः कः? उलूकाः। अन्यपक्षे विश्वामित्रश्च। कः? पक्षी दिवसे द्रष्टुं न पारयति? उलूकाः। उलूकेन सह कविः कं तुलयति? रावणम्। सूर्येण साकं कविः कं तुलयति? इन्द्रम्। गुहा का? कंदरा अथवा दरी। सुमेरु पर्वत गुहायां कः अतिष्ठत्? उलूकाः। लंका गुहायां कः अतिष्ठत्? रावणः। शिला का? पाषाणाः अथवा प्रस्तरम्। सुरद्विषाः के? राक्षसाः। जगत्प्रभुः कः? विष्णुः। प्रसहिष्णुः कः? विष्णुः। वैष्णवाः कः? विष्णुः। विष्णोः चक्रस्य नाम किम्? सुदर्शन चक्रम्। कंदरम् मित्युक्ते किम्? ग्रीवाम्। अन्यपक्षे गुहा अप्रसहिष्णुः कः आसीत्? राक्षसराज रावणः। असुराणां स्वामी कः? रावणः। अन्यपक्षे शुक्राचार्याः। शंखस्य पर्यायपदं किम्? कम्बू अथवा निधिः। विभिन्न शंखाः अत्र विभिन्न शब्दार्थः कः? विनाशिताः। कलुषी भव इत्यत्र प्रत्ययः कः? च्वी प्रत्यय अभूत तद्भावे च्वी इत्यनेन सूत्रेण। मद शब्दस्यार्थः कः? गर्भाः। दन्ती कः? गजाः। पुष्पक विमानं कस्य आसीत्? रावणस्य। मनुष्यधर्मणः अत्र मनुष्य शब्दस्यार्थः कः? कुबेराः। मानस शब्दाः कस्मिन् लिंगे अस्ति? पुंलिंगे। कुबेरस्य निधेः नाम किम्? शंखाः। शंखनिधिं कः अचोरयत्? रावणः। कस्मात् कुबेरः व्याकुलोऽभूत्? रावणः शंखनिधिं अचोरयत् इति हेतोः। कुबेरस्य कति निधयः भवन्ति? ते च के? कुबेरस्य नवनिधयः भवन्ति। यथा महापद्मश्च पद्मश्च शंखो मकर कच्छपौ मुकुंद कुंडनीराश्च खर्बश्च निधयो नवाः। पुष्पक विमानं सर्वादौ कस्य निकटे आसीत्? कुबेरस्य। कुबेरात् पुष्पक विमानं कः अपाहरत्? रावणः। श्रीरामः यदा रावणम् अवारयत् तदा पुष्पक विमानं कुबेराः कस्मै उपहारत्वेन
अददात् श्रीरामाय केन विमानेन उपविश्य श्रीरामः वानरेण साकम् अयोध्यां प्रत्याबभ्रुते पुष्पक विमानेन मानसः इत्यस्य निर्माणं कः अकरोत् ब्रह्मा ब्रह्मा केन मानस सरोवरस्य निर्माणम् अकरोत् मनसा मनसा यस्य सरोवरस्य निर्माणमभूत् तस्य सरोवरस्य नाम किं मानस सरोवरः रणशब्दस्यार्थः कः युद्धम् प्रचेताः कः वरुणः अन्यपक्षे वाल्मीकि हुंकारं कः अकरोत् रावणः अद्य एतावत् पर्यन्तं 12 भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः 13 भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।